चकारवेगं तु महाबलस्तदा मदिं च चक्रेस्य वदे महाकपिः सतस्य दानष्टहयान् महाजवान् समीहितान् बारसहान् विवर्धने जगानवीरपदिवायुषेविते तलप्रहारै भवनात्मजः तदस्थलेनाभिहतो महारथः सतस्य पिङ्गाधिपमन्त्रिनिर्जितः प्रभग्ननीड परिमुक्तकूबर पबादभूमौ हतवाजिरम्बरात् सतं परित्यज्य महारथो रथं सकार्मुकगत्कदरकमुत्पदन् तदोभियोगात् ऋषिरुक्तवीर्यवान् विहाय देहं मरुतामिवालयम् ततः कपिस्तं विचरन्दमम्बरे पदत्रिरजानिलसिद्धसेविते समेध्य तं मारुततुल्यविक्रमः क्रमेण जग्राह सपदायोर्दृढम् सतं समाविद्य सहस्रशः कपिर्महोरगं गृह्य इवाण्डजेश्वर मुमोच वेगान् पितृतुल्यविक्रमो महीतले संयदि वानरोत्तमः।